अथ अष्टषष्टितमोऽध्यायः। वृश्चिकराशेः अनुराधानक्षत्रस्य प्रथमचरणम्। शिव उवाच। कल्याणनगरे देवी मायापुर्या समीपतः तिष्ठति वणिक्जनोऽप्येकः धनाढ्यो धनगर्वितः। क्रयं च कुरुते नित्यं विक्रयं च सदा करोत्। महालोभवशा देवी न दानं कुरुते क्वचित्। तस्य भार्या विशालाक्षी पुंश्चलीकुलटाधमा। पुत्रद्वयं वरारोहे पुंश्चल्या समभूतदा। एको द्यूतरतः पुत्रो द्वितीयो ब्राह्मणीरतः। वैश्येनैव विशालाक्षी धनं च बहु सञ्चितम्। प्रत्यहं भुज्यते चागं विक्रयं कुरुते सदा। वृद्धे सती महादेवी वैश्यस्य मरणो ह्यभूत्। यमदूतैस्तदा बद्ध्वा निक्षिप्तो नरकार्णवे। स्वरूपं दर्शयामास तस्मै वैश्याय भो शिवे। 90 वर्षसहस्राणि घोरे नरकदारुणे। महाकष्टं तदा प्राप्तः कृमिभिः घोररूपिभिः। ततो व्याघ्रस्य वै योनिं काककुक्कुटयोः पुनः। मानुषत्वं पुनर्यातः पुत्रकन्या विवर्जितः। पुनर्विवाहिता सा तु या पत्नी पूर्वजन्मनि। रोगवत्यभवेत् सोग्रा मृतवत्सा पुनः पुनः। एका पत्या तदा जाता पुनः पुत्रो न जायते। यदा सर्वस्वदानं वै सूर्यस्याराधनं यथा। हरिवंशं श्रवणं देवी दुर्गा स्तोत्रं जपं तथा। गायत्री मूलमन्त्रेण लक्षजाप्यं यदा भवेत्। तदा पुत्रो भवेत् देवी व्याधिनाशश्च जायते। इति अष्टषष्टितमोऽध्यायः।